हरि ओम अथ श्रीराम रक्षास्त्र विनियोग अस्य श्रीराम रक्षास्त्र मंत्रस्य बुद्ध कौशिक ऋषि श्री सीता रामचंद्रो देवता अनुष्टुप छंद सीता शक्ति श्रीमान हनुमान कीलकम श्रीरामचन्द्रप्रीत्यर्थे राम, राम रक्षास्तोत्र चपे विनियोगः ध्यानम् ध्यायेदजानाहु धृतशरधनुषम् बद्धपद्मास्वनस्थम् पीतम् वासोऽवसानम् నవ నేత్రం ప్రసన్న వామాంకు కూఢ సీత కమలం మిల్లల్లోచనం నిర్దాభం దదత దర్జుటా మండలం రామచంద్రం అథ స్తోత్రం चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसाम् महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामम् रामं राजीवलोचनम् जानकीलक्ष्मणोपेतं जटामुकुटमण्डितम् सासे नक्तं नक्तञ्चरान्तकम् स्वलीलिया जगत्रातु माविर्भूतमजम् विभुम् रामरक्षाम पठेत प्राज्ञः पापगनिम् सर्वकामदाम् शिरो मे राघवा पातु भालम् दशरथात्मजः कौसल्येयो दृशौ पातु प्रियः श्रुते घ्राणम् पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठं भर्तवन्दितः स्कन्धौ दिव्यायुध पातु भुजौ भगनेश् कार्मुकः करौ सीतापते पातु हृदयम् जामदगन्यजित मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटिपातु सग्धिनी हनुमत्प्रभुः गुरुरघुत्तमः पातु, हनुमत पातु रक्षः कुलविनाश कृत जानुनी सेतु कृत पातु जङ्घे दशमुखान्तकः पादौ भीषणश्रेदः पातु रामोऽखिलम् वपुः एतां राम्बलोपेताम् रक्षां यः सुकृते पठेत् स चिरायु भवेत। पाताल भूतल विनयी भवेत् पातालभूतलव्योमोचारिणश्चिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति राम भद्रेति रामचन्द्रेति वा स्मरन् नलो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धार्ये तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामिदम् यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जय मङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि रक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुद्धकौशिकः आरामः कल्पवृक्षाणाम् विरामः सकलापदाम् अभिरामस्त्रीलोकानाम् रामः श्रीमांस्तनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरेकविशालाक्षौ चिरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्थितौ ्रात्रौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानाम् श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुल् निहन्तारौ त्रायताम् नूरघुत्तमौ आत्तसज्जधनुषा विशु सपृशा वक्ष्या शुगु शृङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पथै सदैव गच्छताम् सन्नद्धः कवची खड्गे धरो युवा गच्छन् मनोर्थानश्च रामः पातु सलक्ष्मणः रामो दाशरथेशूरो लक्ष्मणानुचरो बली काकुतस्थः पुरुषः पूर्णः कौसल्येयो रघूत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् प्रमेय पराक्रमः इत्येतानि जपन् नित्यम् मद्भक्तः शद्ध्यान्वितः अश्वमेधाधिकम् पुण्यम् सम्प्राप्नोति न संशयः रामम् दूर्वादलश्यामम् पद्माक्षम् पीतवाससम् स्तुवन्ति नामभिर्दिव्यैर्न ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरम् काकुतस्थं करुणार्णवम् गुणनिधिं विप्रियम् धार्मिकम् राजेन्द्रं सत्यसंधं। दशरथतनयं श्यामलं शान्तमूर्तिं। वन्दे लोकाभिरामं। रघुकुलतिलकं राघवं रावणारिम् रामाय राम भद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भर्ताग्रज राम राम श्रीराम रामरणकर्कश राम राम श्रीराम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा सम्रामि श्रीरामचन्द्रचरणौ वत्सा गृणामि शिरसा श्री नमामि श्रीरामचन्द्रचरणौ श्री शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालोर् नान्यम् जानेनैव जाने न जाने, जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा गुरुतो मार्त्तिर्यस्य तम् वन्दे रघुनन्दनम् लोकाभिरामम् रणरङ्गधीरम् राजीवनेत्रम् रघुवंशनाथम् कारुण्यारूपम् करुणाकरन्तम् श्रीरामचन्द्रम् शरणम् प्रपत्ति मनोजवन्मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम् वातात्मजं वानरयोथमुख्यम् श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम, राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदां हरतारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनम् भोगीजानाम् अर्जनम् सुखसम्पदाम् तर्जनम् यमदूतानाम् राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामम् रमेशं भजे रामेणाभितादिशाचर्चम् रामाय तस्मै नमः रामान्नास्ति परायणम् परतरं रामस्य दासो असम्यहम् रामे चित्तलयः सदा भवतु मे भो राम ममुर राम रामेति रामेति रमे रामे मनोर्मे सहस्रणां तत्तुल्यम् राम नाम वरानने हरिः ओं तत्सत् श्रीबुद्धकौशिक मुने विरचितम् श्रीराम रक्षास्तोत्रम् सम्पूर्ण